ईशान वेदकोक्यस्तस्विरस्य नाम अतो देवावन्तरायदा विष्णुर्विक्रमे कृतिका सप्तदाममेः इदं विष्णुर्विक्रमे वेदानिदेवता समोढवस्य वातुंसरे श्रीनिपदा विक्रमे विष्णार्णोपादाभ्यः द्वादमानि धारयन् विष्णाकर्माणि विस्तृतो मुदानि वस्पडे इन्द्रश्रेयशकाः तद्विष्णाः परमं पदं दुरावसन्दरोदयः दिवे वडज्वरादरा तद्विप्राड विवन्यवराग्रवागं सत्सविन्दते विष्णोर्य परमं पद मर्याप्यानन्दरायाय सर्वस्तोमोते तात्रमुत्तममहाद्भवति सर्वस्यार्थे सर्वस्त्रितै सर्वमेव तेनाप्नोति सर्वं द्वेदि श्रीपद्मवत्सराग्नेश्वर स्वामिदेवताभ्यो नमः ॐ षण्णामित्रसंवरुणः षण्णामवत्पर्यवां षण्ण इन्द्र बृहस्पतिः षण्ण विष्णुरुक्रमः नमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि हृदं वदिष्यामि सत्यं वदिष्यामि तन्नाम वद तद्वत्